दशमस्कन्धः अथ चतुस्त्रिंशोऽध्यायः 34th chapter. श्रीशुक उवाच एकदा देवयात्रायां गोपाला जातकौतुकाः प्रययुस्ते अम्बिकावनम् श्रीशुक उवाच एकदा देवयात्रायां गोपाला जातकौतुकाः अनोभिरनुद्युक्तैः प्रययुस्ते अम्बिकावनम् तत्र स्नात्वा सरस्वत्याम् देवं पशुपतिं विभुम् आनर्चुः अर्हणैर्भक्त्या देवीं च नृपतेऽम्बिकाम् तत्र स्नात्वा सरस्वत्याम् देवं पशुपतिं विभुम् आनर्चुः अर्हणैर्भक्त्या देवीं च नृपतेऽम्बिकाम् भावो हिरण्यं वासांसि मधु मधु अन्नमादृताः ब्राह्मणेभ्यो ददुः सर्वे देवो न प्रीयतामिति भावो हिरण्यं वासांसि मधु मधु अन्नमादृताः ब्राह्मणेभ्यो ददुः सर्वे देवो न प्रीयतामिति ऊषुः सरस्वती तीरे जलं प्राश्य धृतव्रताः रजनीं तां महाभागा नन्दसुनन्दकादयः ऊषुः सरस्वती तीरे जलं प्राश्य धृतव्रताः रजनीं तां महाभागा नन्दसुनन्दकादयः कश्चिन्महानहिस्तस्मिन् विपिनेति बुभुक्षितः यदृच्छया गतो नन्दम् आगतो नन्दम् यदृच्छया आगतो नन्दम् शयानमुरगोग्रसीत् कश्चिन्महानहिस्तस्मिन् विपिनेति बुभुक्षितः यदृच्छया आगतो नन्दम् शयानमुरगोग्रसीत् चुक्रोशाहिनाग्रस्तः
शाहिनाग्रस्तः शुक्रोशाहिनाग्रस्तः कृष्ण कृष्ण महानयम् कृष्ण कृष्ण महानयम् कृष्ण कृष्ण महानयम् सर्वो मां ग्रसते तात सर्वो मां ग्रसते तात सर्वो मां ग्रसते तात प्रपन्नं परिमोचय प्रपन्नं परिमोचय प्रपन्नं परिमोचय सचक्रोशाहिनाग्रस्तः कृष्ण कृष्ण महानयम् सर्वो मां ग्रसते तात प्रपन्नं परिमोचय तस्य चाक्रन्दितं श्रुत्वा तस्य चाक्रन्दितं श्रुत्वा तस्य चाक्रन्दितं श्रुत्वा गोपाला सहसोत्थिताः गोपालाः सहसोत्थिताः गोपालाः सहसोत्थिताः ग्रस्तं च दृष्ट्वा विभ्रान्ताः ग्रस्तं च दृष्ट्वा विभ्रान्ताः ग्रस्तं च दृष्ट्वा विभ्रान्ताः सर्पं दिव्यदुर्मुखैः दिव्यधुर्मुखैः सर्पं दिव्यधुर्मुखैः कस्मिधाक्रन्दितं श्रुत्वा गोपालाः सहसोत्थिताः ग्रस्तं च दृष्ट्वा विभ्रान्ताः सर्पं दिव्यधुर्मुखैः फलातैर्दह्यमानोऽपि फलाते दह्यमानोऽपि फलाते दह्यमानोऽपि नामुञ्जन्तम् उरङ्गमः नामुञ्चन्तम् पुरङ्गमः नामुञ्चन्तम् पुरङ्गमः तमस्पृशत्पदाभ्येत्य तम् अस्पृशत्पदाभ्येत्य तम् अस्पृशत्पदाभ्येत्य तम् अस्पृशत्पदाभ्येत्य भगवान् सात्वतां पतिः भगवान् सात्वतां पतिः भगवान् सात्वतां पतिः अतावेर्दह्यमानोऽपि नामुञ्चन्तम् पुरङ्गमः तम् अस्पृशत्पदाभ्येत्य भगवान् सात्वतां पतिः स वै भगवतः श्रीमत् वै भगवतः श्रीमत् स वै भगवतः श्रीमत् पादस्पर्शहता शुभः पादस्पर्शः शुभः पादस्पर्शः शुभः तेजे सर्पवपुर्हित्वा भेदे सर्पवपुर्हित्वा भेदे सर्पवपुर्हित्वा रूपं विद्याधरार्चितम् रूपं विद्याधरार्चितम् रूपं विद्याधरार्चितम् सर्वे भगवतः श्रीमत् पादस्पर्शहता शुभः भेदे सर्पवपुर्हित्वा रूपं विद्याधरार्चितम् तम् अपृच्छद् हृषीकेशः अपृच्छद् हृषीकेशः तम् अपृच्छद् हृषीकेशः प्रणतं समुपस्थितम् प्रणतं समुपस्थितम् प्रणतं समुपस्थितम् दीप्यमानेन वपुषा दीप्यमानेन वपुषा दीप्यमानेन वपुषा पुरुषं हेममालिनम् पुरुषं हेममालिनम् पुरुषं हेममालिनम् तम् अपृच्छद् हृषीकेशः प्रणतं समुपस्थितम् दीप्यमानेन वपुषा पुरुषं हेममालिनम् ओ भवान् परया लक्ष्म्या को भवान् परया लक्ष्म्या को भवान् परया लक्ष्म्या रोचते अद्भुतदर्शनः रोचते अद्भुतदर्शनः रोचते अद्भुतदर्शनः कथं जुगुप्सितामेताम् कथं जुगुप्सितामेताम् कथं जुगुप्सितामेताम् गतिं वा प्रापितो वशः वा प्रापितो वशः प्रतिं वा प्रापितो वशः को भवान् परया लक्ष्म्या रोचते
सुतदर्शनः कथं जुगुप्सिता मेधां गतिं वा प्रापितो वशः सर्प उवाच सर्प उवाच अहं विद्याधरः कश्चित् अहं विद्याधरः कश्चित् दर्शन इति श्रुतः सुदर्शन इति श्रुतः प्रिया स्वरूप संपत्त्या श्रिया स्वरूपसम्पत्त्या मानेनाचरं दिशः विमानेनाचरन् दिशः सर्पोवाच अहं विद्याधरः कश्चित् सुदर्शन इति श्रुतः श्रिया स्वरूपसम्पत्त्या विमानेनाचरन् दिशः ऋषीन्दिरूपान् अङ्गिरसः ऋषीन्विरूपान् अङ्गिरसः साहसं रूपदर्पितः प्राहसं रूपदर्पितः तैरिमां प्रापितो योनिम् तैरिमां प्रापितो योनिम् प्रलब्धैः स्वेन पाप्मना प्रलब्धैः स्वेन पाप्मना ऋषीन्विरूपान् अङ्गिरसः प्राहसं रूपदर्पितः तैरिमां प्रापितो योनिम् प्रलब्धैः स्वेन पाप्मना शापो मे अनुग्रहायैव शापो मे अनुग्रहायैव तस्तैः करुणात्मभिः करुणात्मभिः यदहं लोकगुरुणा यदहं लोकगुरुणा पदा स्पृष्टो हता शुभः पदास्पृष्टो हता शुभः शापो मे अनुग्रहायैव कृतस्तैः करुणात्मभिः यदहं लोकगुरुणा पदास्पृष्टो हता शुभः तं त्वाहं भवभीतानां प्रपन्नानां भयापहम् प्रपन्नानां भयापहम् आपृच्छे शापनिर्मुक्तः आवृच्छे शापनिर्मुक्तः पादस्पर्शादमीव हन् पादस्पर्शादमीव हन् तं त्वाहं भवभीतानां प्रपन्नानां भयापहम् आवृच्छे शापनिर्मुक्तः पादस्पर्शादमीव हन् प्रपन्नोऽस्मि महायोगिन् प्रपन्नोऽस्मि महायोगिन् महापुरुष सत्पते महापुरुष सत्पते अनुजानीहि मां देव अनुजानीहि मां देव सर्वलोकेश्वरेश्वर सर्वलोकेश्वरेश्वर प्रपन्नोऽस्मि महायोगिन् महापुरुष सत्पते अनुजानीहि मां देव सर्वलोकेश्वरेश्वर ब्रह्मदण्डात् विमुक्तोऽहम् ब्रह्मदण्डाद्विमुक्तोऽहम् सद्यस्ते च्युतदर्शनात् सद्यस्ते
दर्शनात् यन्नाम गृह्णन् अखिलान् यन्नाम गृह्णन् अखिलान् यन्नाम गृह्णन् अखिलान् श्रोत्रेणात्मानमेव च श्रोत्रेणात्मानमेव च श्रोत्रेणात्मानमेव च सद्यः पुनाति किं भूयः सद्यः पुनाति किं भूयः सद्यः पुनाति किं भूयः तस्य स्पृष्टः पदाहिते तस्य स्पृष्टः पदाहिते तस्य स्पृष्टः पदाहिते ब्रह्मदण्डाद्विमुक्तोऽहं सत्यस्तेऽच्युतदर्शनात् यन्नाम गृह्णन् अखिलान् स्तोत्रात्मानमेव च सद्यः पुनन्ति किं भूयः तस्य स्पृष्टः पदाहिते ब्रह्मदण्डात् ब्रह्मदण्डाद्विमुक्तोऽहं सत्यस्तेऽच्युतदर्शनात् यन्नाम गृह्णन् अखिलान् श्रोत्रेणात्मानमेव च सद्यः पुनाति किं भूयः तस्य स्पृष्टः पदाहिते श्रीहरये नमः श्रीहरे